अश्वम अहम अरिणः अहम अश्वम त्वं कुतः आगच्छसि यं वनमेव रोचते नराः मां पालयन्ति किमर्थं नराः त्वां पालयन्ति अहं वाहनानि मनुष्यान् च वहामि अतः नराः मां पालयन्ति किं नराः तुभ्यम् आहारं यच्छन्ति नराः मह्यं यच्छन्ति त्वं किं भक्षयसि अहमापि तृणमेव भक्षयामि अहं शीघ्रं धावामि त्वं कथं धावसि अहमापि शीघ्रं धावामि तव शृङ्गे अतिसुन्दरे स्तः धन्यवादाः मम पुच्छं सुन्दरम् अस्ति आम् तव पुच्छम् अतीव सुन्दरम् त्वं मया सह अत्रैव वस अहं वनं गच्छामि कट् किमर्थम् एवं वदसि किं तुभ्यं नगरं न रोचते यं वनमेव रोचते अस्तु त्वं वा